संक्रमणम् संस्कृत संक्रमणम् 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 संस्कृत संक्रमणम् वंदे संस्कृत मातरम् सर्वेभ्यः सुप्रभातम्। स्वस्ति श्री शार्वरि कार्तिक शुक्ल एकादश्याः बुधवासरस्य तदनु विंशत्युत्तर द्विसहस्रवर्षस्य नवंबर पंचविंशति दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृत भारती तेलंगाणा। संप्रति वार्ताः श्रूयन्ताम् प्रवाचकः अम्बालं पार्थसारथिः, वार्ता संपादकः श्री सामल मोहनः। अद्यतन वार्ताः। करोना कीटानोः निवारणे यूरोप देशाः विफलाः संजाताः। तस्मात् एव कारणात् करोना द्वितीयोर्मिः आरब्धा। आगामि वर्षस्य प्रारंभे एव तृतीयोर्मिः अपि भवितुम् अवकाशः अस्ति इति च अन्तर्राष्ट्रीय वैद्य आरोग्य संस्था प्रतिनिधि डेविड नबार्रो महोदयः स्विट्जरलैंड देशे एकस्मिन् पत्रकाराणां साक्षात्कारे अकथयत्। भारते करोनायाः द्वितीयोर्मिः प्रारब्धे सति करोना अतिव्याप्तेः सन्दर्भे प्रधानी श्रीमान् नरेन्द्र मोदी वर्यः अष्टविधराज्यानां मुख्यमंत्रिभिः सह अन्तर्जाल माध्यमेन समावेशं समचालयत्। समावेशेस्मिन् भाषमानः मोदी वर्यः करोना निवारक सूचिका विषये ग्लोबल संस्थाभिः सह चर्चाः प्रचलन्ति। तावता सर्व राज्य सर्वकाराः अपि शीतलीकरणार्थं व्यवस्थां कृत्वा संसिद्धाः भवेयुरिति च अवोचत्। ह्यः प्रातः तिरुमल दर्शनाय रेणिगुंट विमानाश्रयं समागते भारतराष्ट्रपतिः श्रीमान् रामनाथ कोविंद वर्याय, राज्यपालः श्रीमान् बिश्वभूषण महोदयः, मुख्यमंत्री श्रीमान् जगन्मोहन रेड्डी महोदयः च विशेष स्वागतम् अकुरुताम्। सती समेतः राष्ट्रपति महोदयः पद्मावती मातुः दर्शनं कृत्वा तदनन्तरं कञ्चित्कालं यावत् विश्रान्तिं स्वीकृत्य ततः परं तिरुमल श्री वेंकटेश्वर स्वामिनः दर्शनम् अकरोत्। कर्नूलु जनपदस्य ओर्वकल्लु विमानाश्रये विमानानां समीकरणकेन्द्रं तथा निर्वहणकेन्द्रं च संस्थापनाय राज्य विमानाश्रयाभिवृद्धिशाखा विचिन्तयति। यतः विमानानां समीकरणार्थं निर्वहणार्थं च सर्वदा शंशाबाद अथवा बेंगलुरु गन्तव्यं भवति। अस्मिन् विषये आगामि डिसेंबर मासे स्पष्टता भविष्यति इति च समाचारः। गुंटूरु जनपदस्य सूर्यलंका वायुसेना केन्द्रे ह्यः आरभ्य भारत वैमानिक दलं विविध क्षिपणीनां प्रयोगान् निर्वहति। अस्य मासस्य चतुर्विंशतिः पञ्चविंशतिः सप्तविंशतिः डिसेंबर प्रथम द्वितीय दिनांकेषु च कंबाइन मिसाइल वेहिकल द्वारा भूतलात् आकाशे निर्देशित लक्ष्यान् छेत्तुम् आकाश इग्ला स्पाइडर ओएसए एकेएम क्षिपणीः परीक्षितुम् अवकाशः अस्ति। गंगासागरे निवर झंझावातस्य विषये आंध्रप्रदेश सर्वकारः जागरूकः अभवत्। कोस्तांध्र रायलसीमा प्रांतद्वयस्य समुद्रतीर प्रदेशेषु सूचना केन्द्राणि समायोजयत्। कोस्ता प्रांते सर्वतीर प्रांतेषु प्रथम अत्यवसर सूचना संप्रेषिता। अधुनायं यंझावातः गंगासागरे पुदुच्चेरीतः अशीत्यधिक त्रिशत किलोमीटर दूरे वर्तते। अद्य सायं कर्तिकल महाबलिपुरम मध्ये तीरं पारयितुम् अवकाशः अस्ति। अस्मिन् समये एकघण्टायां विंशत्यधिक एकशत किलोमीटर परिमित वेगेन वायुप्रसारः भवितुमर्हति इति च समाचारः। तेलंगाणायां भाग्यनगर बृहन्नगरपालिका निर्वाचन सन्दर्भे विविध राजनैतिक दलीयाः प्रचारं कुर्वन्तः सन्ति। ह्यः हप्सीगुडायां भाषमानः बीजेपी राज्याध्यक्षः श्रीमान् बंडि संजयवर्यः बीजेपी विजयिनं कुर्वन्ति चेत् पातबस्ती मध्ये विद्यमानान् रोहिंग्यान् पाकिस्तान देशीयाञ्च भारतात्येव संप्रेषयामः, रोहिंग्या जनैः विना एव निर्वाचनकार्यक्रमः चलेत् इति च अवदत्। भाग्यनगरे ह्यः
पंचाशत् प्रतिशतम् नगरीय आरटीसी लोकयानानि मार्गेषु समागतानि तथैव षड्विंशति बस्पास् केन्द्राणि आरभ्य प्रातः सार्ध सप्तवादनतः रात्रौ सपाद अष्टवादनपर्यन्तं सञ्चालनाय आरटीसी अधिकारिणः निर्णयं स्वीकुर्वन् इति वार्ताः अद्यतनं सुभाषितम्। उपकर्तुं प्रियं वक्तुं कर्तुं स्नेहमकृत्रिमं सज्जनानां स्वभावोऽयं केनेन्दुःशिशिरीकृतः। भावः सज्जनाः विशेषकारणं विनापि उपकारं कुर्वन्ति, प्रियवचनानि वदन्ति, निर्व्याजस्नेहञ्च कुर्वन्ति, एषः तेषां स्वभावः अस्ति। चन्द्रः न हि केनापि शीतलीकृतः, स तु स्वभावतः एव शीतलः भवति। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु, धन्यवादाः। पाठयेम संस्कृतं जगति सर्वमानवान्।